హలో అండి, అందరూ బాగున్నారా? ఈరోజు లక్ష్మీదేవికి చాలా ఇష్టమైన కనకధర స్తోత్రం పాడుకుందామండి. అంగం హరే పులకభూషణ మాశ్రయంతి భృంగాంగనేవ మకులాంభరణం తమాలం అంగీకృతా కిల విభూతి రపాంగలీలా మాంగళ్యదాస్తు మమ మంగళ దేవతాయాః ముగ్ధా ముహుర్విదదతే వదనే మురారేః ప్రేమత్రపా ప్రణిహితాని గతాగతాని మాలాదృశోత్మధుకరేణ మహోత్పలేయా सा मे श्रियं दिशतु सागर संभवायाः आमीलिताक्षिमदिग्यममुदा मुकुन्दम् आनन्दकन्दमनिमेष मनङ्गतन्त्रम् आकेकरस्थितकनीनिक पक्ष्मनेत्रम् भूत्यै भवे नम भुजङ्ग शयाङ्गनायाः बाह्वन्तरे मधुजितस्त्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रधा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तटिदङ्गनेव मातुत्समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गव नन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमादिनि मन्मथेन मय्यापते तदिह मन्दारमीक्षणार्धम् मन्दालसञ्च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुहुर्द्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदर निन्दिरायाः इष्टाविशिष्टमतयोऽपि ययाद्रयार्ध दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिप्रविष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्कर विष्टरायाः दद्यादयानुपवनोद्रविणाम्बुदाराम् अस्मिन्न किञ्चन्न विहङ्गसिसौ विषन्ने दुष्कर्म कर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकाम्बरेति शशिशेखर वल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्न
शक्त्यै नमोऽस्तु रमणीय गुणार्णवारै शक्त्यै नमोऽस्तु शतपत्र निकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तम वल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुर्गोदधि जन्मभूम्यै नमोऽस्तु सोमामृत सोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु साराङ्गयुद्धवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिविरचितायै नमोऽस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवा सरोरुहाक्षी त्वद्वन्दनानि दुरिता हरनोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाकसमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्घस्थितिभिकनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारु जलात्पुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकादिनादगृहिणीं ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वां करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरामिभिरान्वहं त्रयीमयी त्रिभुवन मातरं रमामं गुणादिका गुरुतुरभाग्यभागिनः भवन्ति ते भुवि बुध भाविताशयाः।